नमो वेङ्कटेशाय। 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 विना वेङ्कटेश ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। భక్తులారా, ఇప్పుడు అర్చక స్వాములు మన చేత సంకల్పం చెప్పించబోతున్నారు. శ్రద్ధగా విందాం. ఆయన ఎలా పలికితే అలా పలుకుదాం. చేతులు జోడించి స్వామివారి పాదాలకు నమస్కారం పెట్టుకుంటూ మరొకసారి ఏడుకొండలవాడ వెంకటరమణ గోవింద. చేతులు పైకెత్తి మరొకసారి ఏడుకొండలవాడ. ఓం నమో వెంకటేశాయ. కళ్యాణోత్సవం సేవకు చేసిన భక్తులందరూ నేను చెప్పిన విధంగా సంకల్పం చెప్పుకోవాలను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విదే వికనసే నమః. శ్రీ గోవింద గోవింద గోవింద. శ్రీ మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్రీ శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్మిన్ వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీభూమినీల సమేత శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం కర్మాంగం మమ గోత్రోద్భవస్య. అందరూ మీ గోత్రం చెప్పుకోవాలి. నామధేయస్య అందరూ మీ పేరును చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య అందరూ మీ భార్య పేరును చెప్పుకోవాలి. సహ కుటుంబానాం అందరూ మీ పిల్లల పేర్లను బంధువుల పేర్లను మనసులో స్మరించుకొని మీ కోరికలను ప్రార్థనలు స్వామివారికి విన్నవించుకోవాలండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ ఆనుకూల్యతా సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీల సమేత శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం శ్రీ వైకానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీభూమినీల సమేత శ్రీనివాసార్పణమస్తు. ఓం నమో వెంకటేశాయ. परम पिता श्री वेंकटेश्वर स्वामी बालाजी समस्त जग के पिता हैं। वे हमारा योगक्षेम वहन करते हैं। हम उनकी संतान हैं। यह हमारा सौभाग्य है कि हम उनके ही अंश हैं। जिस प्रकार सूर्य के अंश किरणें होती हैं, उसी प्रकार हम भी भगवान के ही अंश हैं। भगवान का यह सर्वसुंदर स्वरूप हम अपने हृदय में स्थापित करें, तब जाकर के हमें पूर्णतः आनंद प्राप्ति हो सकती है। भगवान की यह परम शक्ति जो है, वह हमें संपूर्ण दुखों से मुक्त कर सकती है। भगवान का यह परिणयोत्सव प्रतिदिन दोपहर 12 बजे यहाँ पर संपन्न किया जाता है। तिरुमला के पावन पर्वत पर आनंद निलयम मंदिर में अनंत कोटि ब्रह्मांड का पालन करने वाले जगदानंद कारक का तिरुमला में होने वाला नित्य कल्याण, यह विवाह उत्सव समस्त जगत की रक्षा करने वाला आनंद उत्सव है। संपंगी प्रदक्षिणा में दक्षिण की ओर मार्ग पर स्थित कल्याण मंडप में पूर्वोन्मुख स्थित कल्याण वेदिका पर श्री मलयप्पा स्वामी का श्रीदेवी भूदेवी माताओं के साथ नित्य कल्याणोत्सव संपन्न होता है। प्रतिदिन दोपहर 12 बजे इसका सीधा प्रसारण आपको दिखाया जाता है श्री वेंकटेश्वर भक्ति चैनल के माध्यम से, और इस चैनल का संचालन कर रही है तिरुमला तिरुपति देवस्थानम्स, आपको दर्शन का पुण्य लाभ प्रदान करने के लिए। और इस SVBC 4 के माध्यम से आपको हिंदी में व्याख्यान सुनाया जा रहा है। हमारे हिंदी भाषियों के लिए परमपिता श्री वेंकटेश्वर स्वामी सबके ऊपर समान कृपा करने वाले हैं। गृह्णन् दत्तागुं सुचिरगुं सुशर्म यतमापः शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पूता पुततमा पुण्या पुण्यतमा मेद्या मेद्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यश्च रश्मिभिः। ॐ एते शतं वरुणये सहस्रं यज्ञाः पाशाविदा पुरोत्राः तेभ्यो नरेन्द्र सवितोत विष्णु विश्वे देवा मुञ्चन्तु वर्चस्वस्य। अस्मिन् कुम्भे वरुणमावाहयामि, प्रचेतसमावाहयामि, रक्ताम्बरधरमावाहयामि, याजस्पतिमावाहयामि। वरुणाय नमः। इदमासनं वरुणाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि, गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। आदौ निर्विघ्नेन परिसमावाह्यतं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनं सकल विबुध प्रौढसैन्यादिनादं मुद्राचक्रे कर्तलयुगे शङ्कदन्तौ ददानं मेघश्यामं शौरिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं विशिष्टतनुजं सूत्रवत्या समेतम्। ओमाग्नेयो यस्मात् जामहे त्वा विश्वे सदा त्वं महितो नृशम्भो वैराजन्ते सहदन्निदत्तां प्रैष्यामदीशो विबुधानां नादर्यामे शस्तां निरदां ददातु। पद्माकारमण्डले ॐ विश्वक्सेनमावाहयामि, शान्तमावाहयामि, हरमावाहयामि, अमितमावाहयामि, नित्यान्नपायनमावाहयामि, तद्दक्षिणे सूत्रवतीमावाहयामि, वामे जयामावाहयामि। सूत्रवती जया समेत श्री विश्वक्सेनाय नमः। इदमासनं विश्वक्सेनाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि, गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। भवद्भिरनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये, वाज्यतां सुपुण्याहं करोमि, कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु। प्रजापतिः प्रियतां प्रीतां भगवान् प्रजापतिः। शाम्यन्तु घोराणि, शाम्यन्तु पापानि, शाम्यन्त्वादितयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि, शाम्यन्तु पापानि, शाम्यन्त्वादितयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि, शाम्यन्तु पापानि, शाम्यन्त्वादितयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवावन्तु यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधानि तदेवनं समूढमस्य वागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्घोपादाभ्यः। ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पसे। इन्द्रस्य युध्यस्य का। तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवीव चक्षुरादतं तद्विप्रासो विपन्यवो जाघ्रुवागुं सस्समिन्दते विष्णोर्यत्परमं पदं द्रविनोदाद्रविणसस्तरस्य द्रविनोदासनरस्य प्रियं सते द्रविनोदा वीरवतीमिषन् द्रविनोदारासते दीर्घमायुः भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्जयत्राः श्रीरङ्गैः सुष्ठुवागुंसस्तनूभिर्विषेम देवहितं यदायुः सतमिन्न शरदो अन्तिदेवा यत्राणचक्रादर्शं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीसतार्गन्धोः आदिर्दिर्द्योरतिरन्तरिक्षमातिर्माता सविता सुपुत्रः विश्वे देवादिति पञ्चजनादिर्जातमदिर्जनित्वं यत्पुण्यं नक्षत्रं तद्वत्कुर्वीतोपव्युषं यदा वै सूर्य उदयति अदनक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वीत यत्कार्यं स्यात् पुण्याहमेव कुरुते। ओम भूः श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यं च कर्मणि पुण्याहं भवन्तो अप्नुवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो अप्नुवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो अप्नुवन्तु पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो रुद्रश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। ओम भूः। ओम भूः श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यं च कर्मणि पुण्याहं स्वस्तिं भवन्तो अप्नुवन्तु कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो अप्नुवन्तु कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो अप्नुवन्तु कर्मणे स्वस्ति। हृद्यास्म हव्यैर्नमसोपसद्य मित्रं देवं मित्रदेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः सदञ्जीवेव शरदस्सवीराः। ओम भूः श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यं च कर्मणि पुण्याहं वृद्धिं भवन्तो अप्नुवन्तु कर्म रुज्यतां पुण्याहं वृद्धिं भवन्तो अप्नुवन्तु कर्म रुज्यतां पुण्याहं वृद्धिं भवन्तो अप्नुवन्तु कर्म रुज्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्ठामयोपस्थानवूर्जे ददातन महेरण यजक्षसेयोपशिवतमोरस्तस्य वाजयतेहनः उषधीरिव मातरः तस्मादरङ्गमामवो यस्य क्षिणाय जिन्वता आपो जनयता जनः पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता सुप्नात्मा पुनन्तु मा देव जनाः पुनन्तु मनवोदय पुनन्तु विश्वायुवः जातवेदः पवित्रवत् पवित्रेण प्राहिमा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतु मृणु यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे उवाभ्यां देवसवितः पवित्रेण शिवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तन्वो वीतमृष्टाः तया मदन्तः सदमार्द्येषु वयग्स्यापतयोरयिनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसापयोभिः ऋतावरी यज्ञये मा पुनीतां बृहद्भिः वर्षिष्ठैर्देववन्नभिः अग्ने दक्षैः पुनाहिमा येन देवाः पवित्रेण आत्मानं पुनदेशना तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सतोद्यामगुं हिरण्मयं तेन ब्रह्मविदोमयं पूतं ब्रह्म मुनीमहे इन्द्रस्तु नीति सहमापुनातु सोमस्वस्यावरुणः समीच्या यमो राजा प्रभृणाभि पुनातु मा जातवेदामूर्जयन्त्या पुनातु तत्संयोरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णो अस्मद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्राच्यां देवार्तिजो मार्जयन्तां दक्षिणायां दिशमासा पितरो मार्जयन्तां प्रतीच्यां दिशगुहा पशवो मार्जयन्तां रीत्यां दिश्या भवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तामदोदरादरैर्नागेभ्यो मार्जयन्ताम्। वास्तोस्पते प्रतिजानी यस्मान् स्वावेशो अनमीवो भवानः यत्त्वे महे प्रतितन्नो जुषस्वाशन्न येदिद्विपुदेशं च दुष्पदे वास्तोस्पदे शग्मया सगुं सदा ते सक्षीमा हिरण्मया गातुमत्या आवह क्षेमोत योगे वरन्नो यूयं पादस्वस्ति विश्वदानः अमीवः वास्तोस्पदे विश्वारूपाण्या विशन् सकासुषे वयेदिनः। वरुणाय नमः विश्वक्सेनाय नमः। पुनः पाद्यर्घ्याचमनीयं समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः। यदा स्मदा स्नानं प्रतिष्ठापयामि शोभनार्थं क्षेमाय पुनरागमनाय च। जी के इस परम पवित्र कल्याण महोत्सव में अब अंकुरार्पण का परम पवित्र कैंकर्य संपन्न किया जाना है। अंकुरार्पण अति अनिवार्य कैंकर्य होता है। यह किसी भी उत्सव के लिए अति अनिवार्य है। इसके बिना दैवी उत्सव दैवी नहीं रहता, वह प्रेताविष्ट हो जाता है। इसलिए अंकुरार्पण अत्यधिक ही महत्वपूर्ण एवं महिमामय कैंकर्य माना जाता है और उत्सव का यह शुभ आरंभ है। अभी तक विश्वक्सेन महाराज की पूजा हुई, जो कि भगवान श्री वेंकटेश्वर स्वामी बालाजी के सर्वसेनाध्यक्ष हैं एवं वे भगवान के किसी भी उत्सव में दायित्व एवं निरीक्षण का कार्य संभालते हैं। भगवान के सर्वसेनाध्यक्ष ब्रह्मोत्सवों में भी उनकी शोभा यात्रा पहले ही निकलती है। वे निरीक्षण करते हैं पूरे क्षेत्र का। भगवान जिस मार्ग से शोभा यात्रा में निकल रहे हैं उसका पूर्वालोकन करते हैं भगवान श्री विश्वक्सेन। उसके पश्चात उनके निर्देश पर उत्सव का शुभारंभ होता है। इस प्रकार भगवान श्री विश्वक्सेन महाराज की पूजा के बाद जलाधिदेव भगवान वरुण देव की पूजा हुई। उनसे अभ्यर्थना करके सृष्टि के समस्त पवित्र नदियों के जलों का आह्वान किया गया। अभिमंत्रित जल है यह, जिससे भगवान की यह पूजा हो रही है, सेवा की जा रही है। यह अंकुरार्पण अत्यंत ही महत्वपूर्ण माना जाता है, क्योंकि अंकुरण के आधार पर ही भविष्य की प्राकृतिक, सामाजिक, राजनैतिक इत्यादि घटनाओं का आंकलन, उसकी भविष्यवाणी की जाती है। अंकुरण जैसा होगा वैसा ही परिस्थितियां बनेंगी, यानी कि अंकुरण अच्छे से होता है, अंकुरित होते हैं बीज अच्छे से, तो समझ लीजिए परिस्थितियां अच्छी होंगी, देश, प्रदेश, समाज। और अंकुरण में समस्या है तो फिर इनमें भी समस्याएं आती हैं। इस प्रकार से अंकुरण अत्यधिक ही महत्वपूर्ण अंकुरार्पण यह कैंकर्य है। अब भगवान को रक्षाबंधनम बांधा जाएगा, वर रूप में उन्हें पूजित करते हुए, क्योंकि जिस प्रकार से हम लोगों के यहाँ जो वैदिक विवाह होते हैं उसमें वर एवं वधू को रक्षाबंधनम बांधे जाते हैं, उसी प्रकार से अभी भगवान को दाहिने हाथ में रक्षाबंधनम बांधा जाएगा। परम पिता तपसो स्वयं पुरग्रे मृतये मृताय ओम शेषमावाहयामि, सहस्रशीर्षमावाहयामि, अनंतमावाहयामि, नागराजमावाहयामि, शेषाय नमः, इदमासनं शेषाय नमः, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि, गुणोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। ओम स्वस्ति नो मिमि नामस्विनाभगत् स्वस्ति देव्यदेर्नर्वणः स्वस्ति भूषासु रोददातन स्वस्ति ध्यावा पृथिवीषु चेतना स्वस्तये वायुम प्रमामहि सोमं स्वस्ति भुवनस्यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तयादित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवावन्भ्रुवः स्वस्तये स्वस्ति नो रुद्रपार्त्वं वासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृते स्वस्ति पन्थामनुचरेम सूर्या चन्द्रवसा पुनर्दताग्नता जानता संगमेमहि स्वस्तयनन्ताक्ष्यमनुष्णुर्महद्भूतं वायुसं देवतानाम् असुरग्नमिन्द्रसखं समद्युप्रोत्युषोनावमिवार्हेम अं होमुचमाङ्गीर्षं गयं च स्वस्त्या त्रेयं मनसा चदाक्ष्यं प्रयतमाणि शरणं प्रपद्ये स्वस्ति संवादे स्वभयन्नो अस्तु शुभगुं शुभम्। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी का यह परम पवित्र विवाह महोत्सव तिरुमला के पावन पर्वत से सीधा प्रसारण द्वारा आपको दिखाया जा रहा है। दोपहर 12 बजे प्रतिदिन भगवान का यह विवाह महोत्सव माता श्रीदेवी एवं माता भूदेवी के साथ उनका यह परम पवित्र विवाह महोत्सव हम लोग उसके दर्शन कर रहे हैं। ये हमारे करोड़ों जन्मों के पुण्यों का फल ही है। लगभग 600 वर्षों पहले 15वीं शताब्दी में श्री अन्नमाचार्य परम भक्त भगवान वेंकटेश्वर स्वामी के अनन्य निष्काम भक्त श्रीमान ताल्लपाका अन्नमाचार्य जी ने इसका शुभारंभ किया था, जिन्होंने अपना संपूर्ण जीवन भगवान के यशोगान में ही समर्पित किया था और हजारों संकीर्तनों की रचना करके भगवान की भक्ति को प्रकट किया था। उनके हजारों संकीर्तन, लगभग 32,000 संकीर्तनों को लगभग 18,000 ताम्रपत्रों में तिरुमला तिरुपति देवस्थानम्स ने सुरक्षित रखा है। अभी भी ये भक्त की विरासत है, यह भक्त का भक्ति है जो कि प्रकट हुई है उनके हृदय से। आज भी भगवान की सेवा में अन्नमाचार्य के संकीर्तनों का गायन किया जाता है। अत्यंत ही भक्तिमय रसमय वे संकीर्तन भगवान के सेवा में गाए जाते हैं। अन्नमाचार्य महाराज ने इस तिरुमला को वैकुंठ के रूप में अभिवर्णित किया है अपने संकीर्तनों में, और उन्होंने श्री कृष्ण की लीलाओं को गायन किया है और कहा है कि हे भगवान वेंकटेश्वर स्वामी, माखन खाने वाले तुम ही हो, तुम ही जो है इस संसार का कल्याण करने वाले हो। श्री कृष्ण अवतार के पश्चात भगवान का यह अवतरण उनकी दृष्टि में इस कलयुग में हम सब का कल्याण करने के लिए ही हुआ है। माना जाता है कि लगभग 5000 वर्ष पहले भगवान वेंकटेश्वर स्वामी ने परम भक्त गोपीनाथ दीक्षित के स्वप्न में आकर के निर्देश दिया था कि हे गोपीनाथ दीक्षित मेरे भक्त, तुम जाओ और वराह स्वामी मंदिर जो वर्तमान में है वहाँ पर जो पुष्करणी है, एक सरोवर है, उसके पास एक चींटियों की बाम्बी है मिट्टी की, वहाँ पर तुम जा कर के उसके अंदर मेरी मूर्ति है उसे निकाल करके उसका यथाविधि पूजन करो। भगवान के निर्देश पर श्री गोपीनाथ दीक्षित महाराज गए वहाँ पर और गोक्षीर से, गाय के दूध से उस मिट्टी को गला करके उस शालिग्राम मूर्ति को प्राप्त किया, जो कि अभी वर्तमान में गर्भगृह में हमें दर्शन दे रहे हैं। भगवान खड़े रूप में शंख चक्र गदा पद्म के साथ भगवान का यह सर्व मंगल स्वरूप हमें दर्शन देता है, जिसके दर्शनों के लिए करोड़ों व्यक्ति यहाँ पर आते हैं। और उसके बाद गोपीनाथ दीक्षित ने वैखानस आगमोक्त पद्धति के अनुसार भगवान का पूजन प्रारंभ किया था 5000 लगभग वर्ष पहले। उसके पश्चात यहाँ पर वैखानस आगमोक्त पद्धति का ही अनुपालन किया जा रहा है। आज जितने भी ये अर्चक स्वामी गण हमें दिखाई पड़ रहे हैं वे सब वैखानस आगमोक्त पद्धति के प्रकांड विद्वान हैं। ये सब अपने जीवन को यहाँ पर इन लोगों ने समर्पित किया हुआ है। वहीं सब परिवार रहते हैं, पीढ़ी दर पीढ़ी भगवान की सेवा में लगे हुए हैं। तिरुमला के अनेक कथाएं हैं, भगवान की अनेक चमत्कार हैं, अनेक लीलाएं हैं। इसलिए आइए एक बार कम से कम तिरुमला के दर्शन करें, भगवान की मूर्ति के दर्शन करें और धन्य हो जाएं। अब देखिए, भगवान को ये दाएं हाथ में रक्षाबंधनम बांध दिया गया है विवाह का। दोनों माताओं के बाएं हाथों में भी रक्षाबंधनम बांधा गया। अब अर्चक स्वामी के दाहिने हाथ में रक्षाबंधनम बांधा जा रहा है, जिससे कि उन पर भगवान का आशीर्वाद बना रहे और वे इस परम पवित्र कैंकर्य कल्याणोत्सव का निर्वहन निर्बाध गति से कर सकें। इसके पश्चात अब अर्चक स्वामी अपने स्थान पर वापस जाते हुए और अब अग्नि प्रतिष्ठापन का अत्यधिक ही महत्वपूर्ण कैंकर्य होने वाला है। इसमें अग्नि को प्रतिष्ठापित किया जाएगा। भगवान अग्निदेव को साक्षी मान करके परम पिता का विवाह जगन्माताओं के साथ संपन्न किया जाएगा वैखानस आगमोक्त पद्धति के अनुसार। महोत्सवाख्यं अग्नि प्रतिष्ठापनं करिष्ये। ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्नां शुद्धैरुक्तैर्वा वृद्वांसं शुद्ध आशीर्वान्मवत्तु। इंद्र शुद्धो नागहि शुद्ध शुद्धाभिरोतिभिः शुद्धो रहिं निधारया शुद्धो ममत्ति सौम्यः। इंद्र शुद्धो हिनो रहिं शुद्धो रत्नानि दास्ये शुद्धो रुत्राणि कृषे शुद्धो वाजं शिशासि मयि देवा ध्रुवणमाय दैव्याहोतारावनिशन्त पूर्वेरिष्टास्यां तर्वा सुवीराः मह्यं जजन्तु मयान् हव्याकोति सत्या मनसो मे अस्तु। ये नो मानिकां गतवर्चनाहं विश्वे देवासो अधिवोचता मे देवी ईषड्वीरुण कृणोत विश्वे देवासः वीर्यत्वं माहास्महि प्रजया मातनो बिर्मारदा मद्विषते सोमराजन्। जातवेधो भुवनस्य रेत इषं च तपसो यज्ञनुष्यते अग्निमस्वद्दादति हव्यवाहनं शमी गर्भाग्ने कृतमस्यान्नं कृतपुरुषश्वासऋतो वहन्ति कृतं पिबन् चैजायक्ष देवान् आयुर्दाग्ने हविषोजुषानो कृतप्रतीको कृतयो निरेधिः कृतं पीत्वा मधुचारकव्यं पिते पुत्रमभिरक्षदाद्वम् अग्न आयाहि वीतये कृणानो हव्यदातये निहोता सत्यबर्हिषि अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देव सवितुप्रसुवा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ब्रह्म जिज्ञानं प्रदं प्रस्ताद्विसीमतश्रुचो वेदावः स बुद्ध्यामास्य विश्वासतस्योनिमतस्यवः। ओम भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः। ओम सोमो दीनकं सोमोर्वन्तमासकं सोमो वीरं कर्मण्यं ददातु साधन्यं वितत्यगं स वेयं पितृश्रवणं यो ददातु तस्मै। सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः। सोमाय नमः। पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि गुणोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धे त्वं नाकस्य वृष्टे झुमानोऽस्तु सप्तर्षीनागं सुकृतां यद्लोकस्तत्रैवं यज्ञं यजमानं च देहि। ओं प्रोक्ष्य सोमं प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धे त्वं नाकस्य वृष्टे झुमानोऽस्तु सप्तर्षीनागं सुकृतां यद्लोकस्तत्रैवं यज्ञं यजमानं च देहि। ओं प्रोक्ष्य पवित्रेस्तो वैष्णव्येस्तो यज्ञेस्तो वायुपूतेस्तो विष्णोर्मनसा भूतेस्तो यज्ञस्य पावनेस्तः परशुरस्पवित्रेस्तो वैष्णव्यो देवसदृशतु नात्मचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः विष्णवे नमः। विष्णोस्तूपोऽसीति प्राच्यां दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो दीत्यर्जनमसि विष्णोस्तूपोऽसि पश्चिमतः सौदत्तां देवेभ्यो विष्णोस्तूपोऽसि श्रुतासि घृतासि ध्रुवासि तारणासि विष्णुमावाह्यामि महाविष्णुमावाह सदा विष्णुमावाह व्यापिनारायणमावाहयामि ब्रह्मण्ण प्रणयिष्यामि यजमानवाचं यच्च प्रणययज्ञं देवता वर्धे त्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तर्षीनागं सुकृतां यत्लोकस्तत्रैवं यज्ञं यजमानं च देहि। ओं प्रणय सोमा प्रणयिष्यामि यजमानवाचं यच्च प्रणययज्ञं देवता वर्धे त्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तर्षीनागं सुकृतां यत्लोकस्तत्रैवं यज्ञं यजमानं च देहि। ओं प्रणय दैवी दुषः पात्राणि देव यध्यायि दक्षिण प्रणितो ब्राह्मेण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्नि सोमानावाहयामि। ప్రజాపతిమావాహయామి, బ్రహ్మాణమావాహయామి, ఇంద్రమావాహయామి, వసూనావాహయామి, మరుతానావాహయామి, రుద్రానావాహయామి, ఆపాపస్పృశ్య శ్రీ మహావిష్ణుమావాహయామి, బృహస్పతిమావాహయామి, మిత్రమావాహయామి, వరుణమావాహయామి, ఆదిత్యానావాహయామి, అశ్వినావాహయామి, భూషణమావాహయామి, కక్షమావాహయామి, కక్షదేవత సోమమావాహయామి, ఔపాసజ్ఞమావాహయామి, అగ్నిదేవత విశ్వేభ్యో దేవానావాహయామి, సర్వదేవానావాహయామి. ఆద్యపాత్రే ప్రజాపతి బ్రహ్మణేదిష్ట నిరూపామి, ఇంద్రాయిష నిరూపామి, అగ్నేదిష్ట నిరూపామి, సోమాయిష నిరూపామి, అగ్ని సోమాభ్యాగునిష్ట నిరూపామి, ప్రజాపతిజిష్ట నిరూపామి, బ్రహ్మణేజిష్ట నిరూపామి, ఇంద్రాయిష నిరూపామి, వసుభ్యోజిష్ట నిరూపామి, మరుభ్యోజిష్ట నిరూపామి, రుద్రేభ్యోజిష్ట నిరూపామి, అభోపస్పృశ్య శ్రీ మహావిష్ణువేజిష్ట నిరూపామి, బృహస్పతేజిష్ట నిరూపామి, మిత్రాయిష నిరూపామి, వరుణాయిష నిరూపామి, ఆదిత్యేభ్యోజిష్ట నిరూపామి, అశ్విభ్యాంజిష్ట నిరూపామి, పూష్ణేజిష్ట నిరూపామి, కక్షాయజిష్ట నిరూపామి, కక్షదేవ సోమాజిష్ట నిరూపామి, ఔపాసజ్ఞాజిష్ట నిరూపామి, యజ్ఞదేవత విశ్వేభ్యో దేవేభ్యోజిష్ట నిరూపామి, సర్వదేవేభ్యోజిష్ట నిరూపామి. ఆద్యం తృప్తిశ్రయామి, చరుం తృప్తిశ్రయామి, అగ్నే జ్యోతిరసి సమిదసి స్వాహ, అమృతమసి వారుణమసి, అంతర్జం రక్షో అంతర్ధారాదేహ, ప్రత్యుష్టకం రక్షో ప్రత్యుష్టారాదేహ, చిత్తతి స్వాతునా త్వచిత్రేణ పవిత్రేణ వసో సూర్యశ్చ రశ్మి స్వాహ, వాక్పతి స్వాతునా త్వచిత్రేణ పవిత్రేణ వసో సూర్యశ్చ రశ్మి స్వాహ, దేవస్వాసవితాత్మనా త్వచిత్రేణ పవిత్రేణ వసో సూర్యశ్చ రశ్మి స్వాహ. కలశం పూర్ణారాధ సమితా గృహీత్వా మూలాగ్రాభ్యాకృత స్పర్శయిత్వా అభ్యర్చాక్షతాద్యాక్షరభిः ఇమామే అగ్నిస్తక రుద్రాయ నమః, అగ్నయే నమః, యమాయ నమః, నిరుతే నమః, వరుణాయ నమః, వాయువే నమః, కుబేరాయ నమః, ఈశానాయ నమః, జాతవేదసే నమః, సహోస్సే నమః, అజ్రాప్రవే నమః, విసర్పిణే నమః, వైశ్వానరాయ నమః, యజ్ఞపురుషాయ నమః. అలుతేన మన్యస్వానుతేన మన్యస్వా సరస్వతేన మన్యస్వా దేవ సవిత పశుమాం. ఓం షష్ఠసహస్రాణ్యేతమక్షయమద్భుతమానయ అయంత ఇత్మహాత్మా జాత వేదస్తేనేత్యస్వర్ధస్వరేద్దవర్ధే చాస్మాన్ ప్రజయా పశుభిర్బ్రహ్మవర్చసేనాన్నాద్యేన స్వమేధయ స్వాహ, బ్రహ్మన్ సోమనిద్వమాదాత్సే ఆదత్స్వా సమేదయ స్వాహ, వాయువ్యాదాగ్నేయాంతం ప్రజాపతే స్వాహ, నైరుత్యాధీశాదాంతమింద్రాయ స్వాహ, అగ్నయే స్వాహ, సోమాయ స్వాహ, అగ్ని సోమాభ్యాం స్వాహ, ప్రజాపతే స్వాహ, బ్రహ్మణే స్వాహ, ఇంద్రాయ స్వాహ, వసుభ్య స్వాహ, మరుభ్య స్వాహ, రుద్రేభ్య స్వాహ. అపోపస్పృశ్య శ్రీ మహావిష్ణవే స్వాహ, బృహస్పతే స్వాహ, మిత్రాయ స్వాహ, వరుణాయ స్వాహ, ఆదిత్యేభ్య స్వాహ, అశ్విభ్యాన్ స్వాహ, పూష్ణే స్వాహ, కక్షాయ స్వాహ, కక్షదేవత సోమాయ స్వాహ, ఉపాసజ్ఞాయ స్వాహ, యజ్ఞదేవత విశ్వేభ్యో దేవేభ్య స్వాహ, సర్వదేవేభ్య స్వాహ. ద్రవ్యాభికార్యాచనం సావిత్ర్యా గృహీత్వా ఓం భూ స్వాహ, ఓం భూ స్వాహ, ఓం స్వ స్వాహ, ఓం భూర్భు స్వ స్వాహ. అదితేన్వమగ్గుస్తాః అనుమతేన్వమగ్గుస్తాః సరస్వతేన్వమగ్గుస్తాః దేవసవిత ప్రాసావీః. ఓం భూః శ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం చ కర్మణి ఆకారాంతే సర్వదోష ప్రాయశ్చిత్తార్థం మతో దేవా షడ్వైష్ణవ హోమం హోష్యేం. ఐతేన మన్యస్వా అనుతేన మన్యస్వా సరస్వతేన మన్యస్వా దేవ సవిత ప్రసువా మమతో దేవావంతు నోయతో విష్ణుర్విచక్రమే పృథివ్యా సప్తదామ విస్వాహ. ఇదం విష్ణుర్విచక్రమే త్రేధానిత దేవదం సమూఢమస్యవాగం శ్రే స్వాహ. త్రీణి పదా విచక్రమే విష్ణుర్గోపాతాభ్యః తతో ధర్మాణి ధారయన్ స్వాహ. విష్ణోః కర్మాణి పశ్యతయతో వృతాని పస్పసే ఇంద్రస్య యుధ్య సకా స్వాహ. తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివీవ చక్షురాదదగ్గ స్వాహ. తద్విప్రాసో విపన్యవో జాఘ్రవాగం సస్సమిన్నతే విష్ణోర్యత్పరమం పదగ్గ స్వాహ. ఓం భూ స్వాహ, ఓం భూ స్వాహ, ఓం స్వ స్వాహ, ఓం భూర్భు స్వ స్వాహ. అల్తేన్వమగ్గుస్తాః అనుమతేన్వమగ్గుస్తాః సరస్వతేన్వమగ్గుస్తాః దేవసవిత ప్రాసావీః. సరోగణము ఆడరో పాడరో అప్సరోగణము. కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే. కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే. కమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గల దేవతలు. కమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గల దేవతలు. ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు. ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము. వెలయగలక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో. వెలయగలక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. ఆడరు పాడరు అప్సరోగణము వీడేమోలిందరో విభవము నేడు. ఆడరో పాడరో అప్సరోగణము ఆడరో పాడరో సంకులం విష్ణుపత్యుదకం శుద్ధం వందే శ్రీ వికనోర్ణవం శ్రీలక్ష్మీ వల్లభారంభాం వికనోమునిమధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురుపరంపరాం. అద భగవతో మహాపురుషస్య శ్రీమదాధినారాయణస్య అచింత్య పరిమితశక్త్య ప్రియమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేక కోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజ వాయువ్యాకాశహంకార మహదౌ వ్యక్తాఖ్య సప్తావర్ణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్ట దిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానామూర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానామదో భాగే మహానాలాయమానస్య పరిరాజస్య శేషస్య సహస్రమనాపరిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిగ్దంటి శుండాదండోద్దంపితే అమరావతి తేజోవతి సంయమని రక్షోవతి సింధువతి గంధవత్యలకావతి యశోవతీతి ఇత్యష్టదేవపురీ విరాజతే ఇంద్రాగ్నీయమనిర్వృతి వరుణ వాయుకుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాన్ లోకాచలవలయితే లవనేక్షుసురాసర్పిదతి క్షీర శుద్ధోదకాఖ్య సప్తార్ణవ పరురుతే జంబూ ప్లక్ష కుశ క్రౌంచ శాకశాలమను పుష్కరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రవలయ సహ్య సుతి మధురుక్ష్వదింజ పార్యాత్రాఖ్య సప్తకులపర్వత విరాజితే. భారత కిం పురుష హారీలావత భద్రాశ్వకేతుకమాల హిరణ్యకర మనక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే మహాసరోరుహాకార 50 కోటి యోజన విస్తీర్ణ భూమండలే లక్ష యోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయా పురదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే మమ అనేక జన్మసు హ్యజన్మని చ ఏతక్షణపర్యంతం బాల్య యౌవన కౌమార వార్ధకేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దుర్తక్షయార్థం దశపూర్వేషాం దశాపరేషాం మధ్వంస్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం కుంభీపాకలోహిత దామాతప సంకాదక కాలసూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తిలై సూర్యమండల పర్యంతం కుతరాసేర్వశసహస్రావసానే ఏకైక తిలాపకర్షణ క్రమేణ సర్వరాశ్రమ సంహిత కాలే శ్రీహరిలోకే నివాసనిత్యర్థం త్రిగుణీకృతాగ్నిస్తోమాత్రాప్తోర్యామ శాంతపన వాజపేయ పౌండరీకాశ్వమేధాది శతక్రత పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సామీప్య సారూప్య సాయుధ్యమిత మోక్ష ప్రసిద్ధ్యర్థం శ్రీ వికరో మునీంద్ర మతానుసారిభిః భృగ్వాదిభిః మన్వాదిభిः వశిష్ఠాదిభిः దివ్య మహర్షిభిः ఉక్త గుహ్య ధర్మశాస్త్ర పురాణ ఇతిహాస ప్రతిపాదిత కన్యాదాన కల్పోక్త సకల ఫలావాప్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య సుదర్శన పాంచజన్య కౌమోదక నందక శారంగాది దివ్య పంచాయతనస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్వైకానస భగవత్ శాస్త్రోక్త మార్గేణ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజస గోత్రోద్భవస్య పరవ్యూహయోంతర్యామ్యచ్చ అవతార స్వరూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజస గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రై కర్మణోఖ్యాతివశాత్ ఉత్పత్తి స్థితిలే కారణభూతస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయానుషేయ ప్రవరాన్విత భారద్వాజస గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణ పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయానుషేయ ప్రవరాన్విత భారద్వాజస గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య కౌస్తుభాలంకృతాయ నిజావతారాయ స్వర్ణ గరుడ వాహనారుడాయ అచింత్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ సకల శాఖాధ్యాయినో అఖిల లోక పవిత్ర గోత్రాయ శ్రవణ నక్షత్రే మకర రాశో జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్వజుశ్యామాదరో సకల వేదాధ్యాయినీం భార్గవచనాప్నుమాన ఔర్వైదులు పంచారుషయ పౌరాన్విత భార్గవస గోత్రోద్భవీం సర్వాలంకారవతీం సకల సురాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్త్ర నివాసినీం ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం ఉత్తర పల్గుని నక్షత్రే కన్యారాసౌ జాతాం ఇమాం శ్రీదేవీ నామ్నీం ఇమాం కన్యాం వృణీమహే దాస్యామి. ఋగ్వ్యజుశ్యామాదరణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సార నైద్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యప గోత్రోద్భవీం సర్వాలంకారవతీం సకల సురాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహుశ్యామలాంగీం కశ్యప ప్రజాపతే సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాశో జాతాం ఇమాం భూదేవీ నామ్నీమిమాం కన్యాం వృణీమహే దాస్యామి. కన్యాం కనక సంపర్ణాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీషయా కన్యాం స్వాలంకృతాం సాధ్వీం సుశీలాయ సమేధసే ప్రయతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ సర్వదేవతాః ఇమాం కన్యాం ప్రణాస్వాం ప్రీణాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్తో అస్తు శుభగుం శుభం. ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र कल्याण महोत्सव में अब परम पवित्र मुहूर्त आसन्न हो रहा है और वह है माताओं द्वारा मांगल्य धारण। भगवान की ओर से मंगल सूत्रों का धारण करवाया जाएगा माताओं को अर्चक स्वामी के द्वारा। इससे पहले यह मंगल सूत्रों का प्रक्षालन किया जा रहा है पवित्र जलों से। इसके पश्चात यथाविधि पूजन मंगल सूत्रों का हल्दी अक्षत इत्यादि से पूर्ण विधियों के साथ पूजन किया जाएगा। भगवान का आशीर्वाद लेकर के भगवान के पूर्ण आदेश से अर्चक स्वामी उन मंगल सूत्रों को लेकर के माताओं के समक्ष पहुंचेंगे और उन्हें यह पवित्र मंगल सूत्र धारण करवाएंगे। किसी भी वैदिक विवाह में मंगल सूत्रों का धारण अत्यंत ही परम पवित्र माना जाता है और अति विशिष्ट और महत्वपूर्ण है मंगल सूत्रों का धारण कल्याण में। भगवान के इस परम पवित्र कल्याणोत्सव में ये तो भगवान का ही कल्याण है, मतलब विवाह है। विवाह का पर्यायवाची ही कल्याण होता है, क्योंकि जब किसी व्यक्ति या किसी व्यक्ति का विवाह होता है या किसी वर और वधू का, तो उसके लिए जीवन का सर्वाधिक आनंदमय क्षण माना जाता है वह विवाह। ऐसे में उस वर और वधू के परिवार वालों सहित अन्य मित्रगण और रिश्तेदार भी इस परम पवित्र विवाह में भाग लेकर के प्रतिभागी बनते हैं और आनंदित रहते हैं। विभिन्न प्रकार के पकवान, विभिन्न प्रकार के तैयारियां, विभिन्न प्रकार के अन्य सामग्रियों को जुटा करके विवाह में भगवान का पूजन करके उस विवाह को संपन्न किया जाता है और आपस में अत्यधिक पारस्परिक प्रेम हमें दिखाई पड़ता है किसी भी विवाह में। इसलिए विवाह का पर्यायवाची शब्द है कल्याण। कल्याणम, श्रीवारी कल्याणम कहा जाता है इस परम पवित्र भगवान के विवाह महोत्सव को। परम पिता का यह कल्याण महोत्सव प्रति दिवस दोपहर 12 बजे यहाँ पर तिरुमला के पावन पर्वत पर संपन्न किया जाता है। इसका दर्शन कोई साधारण दर्शन नहीं है। इसका इतना अत्यधिक महिमा बताई गई है इस कल्याणोत्सव के दर्शन की कि इस कल्याणोत्सव के दर्शन करने से हमारी 21 पीढ़ियों का कल्याण हो जाता है। यानी कि हमसे पहले की 10 पीढ़ियां एवं आने वाली 10 पीढ़ियां इसमें तर जाती हैं, ऐसा भक्तों का विश्वास है। परम पिता का यह महोत्सव हम सब के हृदय में आनंदोल्लास का संचार करता है। परम पिता के इस महोत्सव से सृष्टि का कण कण अत्यधिक ही उल्लास में भर जाता है। आइए हम सब भगवान के इस परम पवित्र कल्याणोत्सव का दर्शन करें, लेकिन शर्त यह है कि हम इसे पूर्ण आस्था, श्रद्धा, विश्वास, निष्ठा के साथ इसका दर्शन करें। कृतज्ञता के भाव मन में लाएं। परम पिता इस पूरे अनंत कोटि ब्रह्मांड के स्वामी हैं। इस पृथ्वी पर भी यहाँ पर हमें रहने दे रहे हैं भगवान। और जो पंचभूत हैं, जल, वायु, भूमि, आकाश, अग्नि, ये सब, इन सब का हमें सबसे समान रूप से सेवन करने का अवसर देते हैं भगवान। ऐसा नहीं है कि कोई पुण्यात्मा को उसे सेवन इसका उपयोग करने दें और जो पापी हैं उनको न दें, ऐसा नहीं है। भगवान के लिए हम सब समान हैं, उनके संतान हैं हम। भगवान कभी पक्षपात नहीं करते। परमपिता सदा ही अपने संतानों को, चाहे वो देवता हों चाहे राक्षस हों, समान रूप से न्याय के साथ अवसर प्रदान करते रहते हैं और पुण्य। ओम प्रजापति सोमगुं राजानमसृजतां तन्त्रयो वेदान्वसृज्यन्तां तान् हस्ते कुरुतानदः सीता सावित्रीं माङ्गल्यं दन्तुनानेन लोकरक्षकहेतवे कण्ठे बध्नामि सुभगे रक्षध्वं भुवनत्रयं श्रीदेव्यै नमः। माङ्गल्यधारणमुहूर्तस्वमुहूर्तोऽस्तु। ॐ प्रजापतिः सोमगुं राजानमसृजतां तन्त्रयो वेदान्वसृज्यन्तां तान् हस्ते कुरुतानदः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतवे खण्डे भद्नाविषुभगे रक्षध्वं भुवनत्रयं भूदेव्यै नमः। माङ्गल्यधारणमुहूर्तस्सुमुहूर्तोऽस्तु। లక్ష్మీ నారాయణ యోగము ఎట్టుగూడె బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము అట్టే లక్ష్మీ నారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు వలుద చక్రవాకాలు వనితకు చాలు. నీవు ఎలమి చక్రాయుధుడవిద్దరికీ తగును. ఎట్టుగూడె బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము అట్టే లక్ష్మీ నారాయణ యోగము. తదయగం రాజా వరుణోన్మన్యతాం హృదయ యజ్ఞశ్రీ పౌత్రమన్నరోదాత్ స్వాహ. इमं मे वरुणस्वदीहमद्याचमणया त्वां वस्त्राचके स्वाहा तत्त्वायामि ब्रह्मणा वन्दमानसदासास्तेजमानो हविर्भिः अहेडमानो वरुणोद्रिगुं समानाय प्रमोषि स्वाहा त्वन्नोऽग्ने वरुणस्य विद्वान् देवस्य हेडावया श्रीष्णाः। ॐ भूस्वः ॐ भूस्वः ॐ स्वस्वः ॐ भूर्भुवस्वस्वः अलतेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसवितप्रासावीः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यं च कर्मणि लाजहोमं होष्येतेन मन्यस्वानुदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवाम् इमान् लाजानामित्यभिगार्य। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तृप्यं च संवरणास्तदग्निरनुमन्यताम् यन्नार्युपप्रोतेऽग्न्यो लाजानामपन्तीं दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवरणास्तदग्निरनुमन्यताम् यन्नार्युपप्रोतेऽग्न्यौ लाजानामपन्तीं दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवरणास्तदग्निरनुमन्यताम् यन्नार्युपप्रोतेऽग्न्यौ लाजानामपन्तीं दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ भूस्वः ॐ भुवस्वः ॐ सुवस्वः ॐ भूर्भुवस्वस्वः तेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसवितप्रासावीः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यं च कर्मणि सर्वदोष प्रायश्चित्तार्थं मतो देवाय षड्वैष्णोहोमं होष्येम् अनुतेन मन्यस्वा अनुतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसुवाम्। ॐ मतो देवा वन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदाम विस्वाहा दं विष्णुर्विचक्रमे त्रेधान तदेवदं समूढमस्य भागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यते यतो व्रतानि पश्यसे इन्द्रस्य युध्य सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुराददग् स्वाहा तद्विप्रासो विपन्यवो जाघ्रवागं सस्समिन्दते विष्णोर्यत्परं पदग् स्वाहा। ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अतेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसवितप्रासावीः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यं च कर्मणि कर्मसाफल्यार्थोपतिष्ठानन्त होमं होष्ये अनुतेन मन्यस्वा अनुतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवाम्। ॐ यदस्य कर्मणोत्यरीरिशं यत्त्वान्यूनमिहाकरम् अग्निस्वस्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकं सूतं करोति स्वाहा अग्नये स्विष्टकृते सूताहुताहुतीनां कामानागुं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपते स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमोष्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तुपदे नमो वास्तुपदे स्वाहा यद्म आत्मनो मिन्दावूदग्निसत्पुनराः जातवेदावचक्षणि स्वाहा पुनरग्निचक्षुरदा पुनरिन्द्रो बृहस्पतिः पुनर्मे अस्मिनायुरं चक्षुरातमक्ष्यो स्वाहा इष्टेभ्यः स्वाहा वसडनिष्टेभ्यः स्वाहा भेषजं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौरार्ध्यै स्वाहा दैवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा समृद्ध्यै स्वाहा आश्रावितमत्याश्रावितं वषट्कृतमत्यनूक्तं च यज्ञातिरिक्तं कर्मणो यच्च हीनं यज्ञपर्वान् प्रतिनन्येति कल्पयन् स्वाहा कृताहुत्रेदेवान् स्वाहा यदोष्येदिशीमहि स्वाहा। समिदसि तेजोऽसि तेजोमय देहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा सप्तदे अग्ने समित सप्तदिह्वा सप्तरसे सप्तधाम प्रियाणि सप्तहोत्रा सप्तदात्वा यजन्ति सप्त योनि रागुणस्वाहुतेन स्वाहा हुतदान विद्वाननुष्टुप घृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापते स्वाहा अग्निर्भुक्तः वेदिर्भुक्तः स्वाहा द्यौर्भुक्तः स्वाहा पृथिवीभुक्तः स्वाहा औषध वनस्पति गन्धर्वाप्सि स्वाहा अग्निर्जीर्णं वेदिर्जीर्णं ज्योतिर्जीर्णं पृथिवी जीर्णं औषध वनस्पति गन्धर्वाप्सि स्वाहा समन्तान् बर्हिषिर्हमिषा घृतेन समादित्यैर्व समिष्णान् मरुद्भिः समिन्द्रेण विश्वे विर्देवे विरन्तां दिव्यं नभो गच्छति यत् स्वाहा आर्द्यशेषमिन्द्राय जुहो विस्वाहा अग्निस्तृप्यतो वेदिस्तृप्यतो ज्योतिस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्मात्यां तृप्यन्तां औषधवनस्पति गन्धर्वाप्सि तृप्यन्तां मे दक्षिणपितरपितामह प्रपितामहादाक्षयमस्तु तृप्यन्ताम् ऐतेन पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सदसन्मे भूयात् स्वाहा सर्वं सर्वं मे भूयात् स्वाहा अक्षतमक्षित्य मे श्रेष्ठाः प्राच्यां देवार्तिजो माध्ययन्तां दक्षिणायां दिश्मासां पितरो माध्ययन्तां प्रतीच्यां दिश्मापशो माध्ययन्तां दीत्यां दिश्याभोसदयो वनस्पतयो माध्ययन्तां ऊर्ध्वायां पश्चिमतः प्रतिमपनया दक्षिणतः प्रतिमपनया उत्तरतः प्रतिमपनया पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि आप्यायन्तामापवोषधयो मरुतां दिवं शुद्ध्यन्तां देवसदनगुं शुद्ध्यन्तां देवसदनम्। शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमार्तयोर्भूतिः आदित्यः सोमो नमः। त्रयायुषं तपदग्ने कश्यपस्य त्रयायुषं यद्धेवानां त्रयायुषं तन्मे अस्तु त्रयायुषं दीर्घायुत्वाय फलाय शताय शतं च वर्चसे त्रयायुषम्। आपोहिष्टामयोपोस्तान ऊर्जे ददातन उषधीरिव मातरः तस्मादरङ्गमामुहो यस्य जिन्वदा आपो जनयदा जनः। बालकृतं वा चरितं वा सत्यहीनं वा पुष्पहीनं वा षडहोदारमुपाग्नये जातवेदसे भगवान् प्रज्वलित ओं नमः। कायेन वाचा मनसेन्द्रियैर्वा वृत्त्यात्मना वा प्रकृते स्वभावान् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि। ब्रह्मणे नमः सोमाय नमः पुनः पाद्यर्घ्याचमनीयं समर्पयामि। ब्रह्मणे नमः सोमाय नमः यदा यज्ञपुरुषाय नमः। आद्योपहारं निवेदयामि गुरोपहारं निवेदयामि। यज्ञपुरुषाय नमः सुमनार्थं क्षेमाय पुनरागमनाय च। तत्सद्ब्रह्मार्पणमस्तु। सर्वं श्री भूनीला समेत श्री श्रीनिवासार्पणमस्तु। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र विवाह महोत्सव में उनके विवाह का जो विवाह होम है उसकी पूर्णाहुति दी जा चुकी है। सभी आह्वान किए गए दिव्य देवताओं को उनके उनके हव्य प्रदान करके ससम्मान विदा किया गया है। परम पिता के इस परम पवित्र विवाह महोत्सव में हम सब प्रतिभागी हैं। यह हमारे करोड़ों जन्मों के पुण्यों का फल है। अब इस वारणमायरम पारंपरिक कैंकर्य के पश्चात भगवान श्री वेंकटेश्वर स्वामी बालाजी के गले में पहनी हुई पुष्पमाला को दोनों जगन्माताओं को, जिन्होंने मांगल्य धारण कर लिया है, वधुएं हैं मातेश्वरी श्रीदेवी महालक्ष्मी के अवतार और धरती माता भूदेवी, दोनों को बारी बारी से यह पुष्पमाला पहनाई जा रही है अर्चक स्वामी के द्वारा। यह एक बहुत ही पवित्र कैंकर्य है। पुष्पमाला अंतरण पहनाई गई माता श्रीदेवी महालक्ष्मी के अवतार को अब भगवान के गले में डाल के पुनः इसे माता भूदेवी के गले में पहनाई जाएगी। यह परम पवित्र कैंकर्य 15वीं शताब्दी में चालू हुआ था, 600 वर्षों से चल रहा है। यह जो कल्याण महोत्सव है, इसका शुभारंभ भगवान के अनन्य भक्त, निष्काम भक्त श्रीमान ताल्लपाका अनमाचार्य महाराज ने किया था। इस कैंकर्य को अब हम पूर्ण श्रद्धा विश्वास के साथ इसका दर्शन करें। ये देखिए, ये सब भक्तगण जो हैं, दंपत्ति गण हैं, यह गृहस्थ लोग हैं। इन्हें यहाँ पर भगवान की कल्याण वेदिका के समक्ष प्रवेश प्राप्त हुआ है, सौभाग्यशाली हैं। इस क्षण वे अपने सांसारिक कामनाओं को भूल करके भगवान के प्रति अपनी निष्ठा भक्ति को प्रदर्शित कर रहे हैं। इनके मुखों पर हम भक्ति की तरंगें देख सकते हैं। भगवान यही अपेक्षा हमसे करते हैं कि हम पूर्ण कृतज्ञ भाव से उनके चरणों में अपने आप को समर्पित करें, तब वे हम पर कृपा कर देंगे। भगवान పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు धनाथो धनाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।